श्रीमद्भागवतम् अध चतुर्थस्कन्धः अध अष्टमोऽध्यायः 22 श्लोकम् तमेव वात्सास्रिय भृत्यवत्सलं मोक्षवेमृत्यपदाब्जबद्धतिम् अनन्यभावे निजधर्मभाविते मनस्य यस्वस्थाप्य भजस्व पूरुषम् नान्यं तदपद्मबलासलोचना दुःखच्चितं ते मृगयामि कञ्चन यो मृग्यते हस्तगृहीतपद्मया श्रियेतरैरङ्गविमृग्यमानया मैत्रेयो उवाच एवं सञ्जल्पितं माधुरा कर्ण्यार्थताकमम्बचक सन्नियम् आत्मनात्मानं निश्चक्रामभिदुःपुरात् नारदस्तदुभाकर्ण्य ज्ञात्वा तस्य चिकेशितं सृष्ट्वा मूतं यगग्नेन पाणिना प्रागविस्मितः अहो तेजक्षत्रियाणां मानभङ्गममृष्यताम् आलोक्ययं कृता तत्ते यत्समादूरस्तसत्वचक नारदो उवाच नातो नाव्यपमानं ते सम्मानं वापि पुत्रक लक्ष्याम कुमारस्य सक्तस्य किरीटनादिषु विकल्पे विद्यमानेऽपि नक्यसन्तोषकेतवः पुंसो मोघमृते भिन्ना यल्लोके निजकर्मभिः हरिदुष्ये ततस्ताद धावन्मात्रेण भूरुषः दैवोपसादितं यावत् वीक्षेश्वरगतिं बुतः अधमात्रोपदिष्टेन योगेनावारुरुत्ससि यत्प्रसादं स वै पुंसां दुराराध्यो मदो मम मुनयः पदवीं यस्य निःशङ्केनोरुजन्मभिः न विदुर्मृगयन्तोऽपि तीव्रयोगसमाधिना अधो निवर्ततामेष निर्बन्धस्तव निष्फलः यदिष्यति भवान् काले श्रेयसां समुपस्थिते यस्य यद्दैव विहितं स तेन सुखदुःखयोगो आत्मानं दोषयन्ते ये तमसः परमृच्छसि पुनादिकान्मुदं लिप्ते तनुक्रोशं पुनातमात् मैत्रीं समानादन्विच्छे न धावैरबुभुज्यते ध्रुवो उवाच सोऽयं समो भगवता सुखदुःखकात्मनान् कदात्मना दर्शितः कृपया पुंसां दुर्दर्शोऽस्मद्विदैस्तुयः अदापि मे अविनीतस्य क्षात्रं घोरमुपेयुषः सृक्ष्या दुर्वशोभानैर्न भिन्ने सजते कृते पदं त्रिभुवनमुत्कृष्टं चिकीर्षौ साधुवत्म मे ब्रूह्यत्यस्मन् पितृभिर्ब्रह्मन् अङ्गैरभ्यनधिष्ठितं नूनं भवान् भगवतो योगजः परमेष्ठिनः विदुदण्डते वीणां किदार्थं जगतोद्गवत् मैत्रेयो उवाच युक्तदा कृतमाकर्ण्य भगवान् नारदस्तथा प्रीतप्रत्यागतं बालं सत्वाक्यम् अनुकम्पया नारदो उवाच जरण्यापि कितबन्धा स वै निश्चेयसस्यते भगवान् वासुदेवस्त्वं भज तत्प्रवरात्मना धर्मात् काममोक्षाख्यं य इच्छरस्येय आत्मनः एकमेव करे सत्र कारणं पादसेवनं तत्पादकच्चपत्रं ते यमुनायास्तटं शुचि पुण्यं मधुवनं यत्र सान्निध्यं नित्यता हरेः स्नात्वानुशवनं तस्मिन् कालिन्द्याशलिले शिवे कृत्वोचितानि निवसन्नात् आत्मनः कल्पिताशनः प्राणायामेन त्रिवृता प्राणेन्द्रियमनोमलं शनैर्यूतस्या विद्यायेत् मनसा गुरुणा गुरुं प्रसादाभिमुखं शश्वत् प्रसन्नवदनेक्षणं सुनासं सुप्रभं चारुकपोलं सुरसुन्दरं तरुण रमणीयाङ्गम् अरुणोष्टेक्षणादरं प्रणदाश्रयणं नृणां शरण्यं करुणार्णवं श्रीवत्साङ्गं घनश्यामं पुरुषं वनमालनं शङ्खचक्रगदापद्मै अभिव्यक्त चतुर्भुजं किरीटिनं कुण्डलिनं केयूरवलयान्वितं कौस्तुभाभरणग्रीवं वेदकौशेषवाससं काञ्चीकलाभवध्यस्तं